श्रीमन्नारायणीयं 14వ दशकं कल्यतां रागम् समनुस्मृततावकाङ्घ्रियुग्मः समनूपङ्गजसम्भवाङ्गजन्मा निजमन्दरमन्तरायहीनं चरितं ते गतयन् सुखं निनाय समये खलु तत्र कर्दमाख्यो द्रिहिणच्छाय भवस्ददीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे गरुडोपरि कालमेककम्रं विलसत्केलिसरोजपाणिपद्मं हसिदोलसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृदाय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतोऽभुः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगाद्गर्दममागधी प्रदीक्षं मनुनोपहृदां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्या दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुवासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपदेषु देवहूत्या शतवर्षमदव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृद्वज्जननोत्सुको न्यवात्सीत् निजभर्तृगिराभवत्निषेवा निरताया मददेवदेवहूत्यां कपिलस्त्वमजायता जनानां प्रदयिष्यन् परमात्मतत्त्वविद्यां वनमेयुषि कर्दमे प्रसन्ने मदसर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दुरेश त्वरितं त्वं परिपाहि मां गदौगात् श्रीहरये नमः।